द्वितीयकक्षा संस्कृतस्य कालांशः। शिक्षकः प्रविशति। हरि ओं महोदय। हरि ओं। उपविशन्तु। ह्यः अहम् एकं सुभाषितं पाठितवान्। आम् महोदय। सर्वे तत् कण्ठस्थीकृतवन्तः वा? आम् महोदय। अस्तु, मिलित्वा वदन्तु। परोपकाराय फलन्ति वृक्षाः, परोपकाराय वहन्ति नद्यः, परोपकाराय दुहन्ति गावः, परोपकारार्थमिदं शरीरम्। उत्तमम्। एतस्य अर्थं वदन्ति वा? आम् महोदय। भवान् वदतु। परोपकाराय फलन्ति वृक्षाः, वृक्षाः फलानि यच्छन्ति। ते स्वयं न खादन्ति। तेषां पर्णानि, फलानि, शाकानि सर्वाणि परोपकाराय एव उपयुक्ताः भवन्ति। अतः अस्माभिः वृक्षाः रक्षणीयाः। सत्यम्। अग्रे किं? भवान् वदतु। परोपकाराय वहन्ति नद्यः, नद्यः अपि स्वस्य जलं स्वयमेव न पिबन्ति, अपि तु सर्वे जन्तवः जलस्य उपयोगं कुर्वन्ति। मानवाः तु जलं विविधरीत्या उपयोगं कुर्वन्ति। परन्तु जलस्य अपव्ययः न करणीयः। सत्यम्। अग्रे भवान् वदतु। परोपकाराय दुहन्ति गावः। भवती अर्थं वदति वा? आम् महोदय। गावः क्षीरं यच्छन्ति परोपकाराय। तेन किञ्चित् एव क्षीरं तासां वत्साः पिबन्ति। शिष्टं क्षीरं मानवाय एव यच्छन्ति। आम्, शोभनम्। अग्रे परोपकारार्थम् इदं शरीरम्। आम्, एवमेव अस्माकं इदं शरीरं वयं परोपकाराय एव उपयोगं कुर्मः। अवगतं वा? आम् महोदय। धन्यवादः महोदय। स्वागतम्। पुनर्मिलामः। पुनर्मिलामः। राम राम महोदय। ओ, कक्षा समाप्ता। गच्छामः। समन्युः। परम, आद्या, रक्षित, विहारिका, बिल्वांच, लक्षितराम, आद्विकः च। धन्यवादः। नाटकस्य निर्देशनं कृतवत्यः पद्मिनी भगिनी, मान्या शशिकला भगिनी च।